सहस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिन् विश्वतो वृत्वा अच्युतिष्ठदशाङ्गुलम् पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वशेषानः यदन्येनातिरोहतिः एतावामस्य महिमाम् अतो जागूश्च पौरुषः पादो अस्य विश्वभूतानि त्रिपादस्यामृतं दिविः त्रिपादोद्भवधायत् पुरुषः पादो शेह भवत् पुनः ततो विश्वज्ञग्रामतो सहस्रने तस्मात् विराजयायत विराजो हरिपुरुषः स जातो अच्युतिष्ठतः पञ्चाद्भूमिमतो पुरः यद्भव